श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्री गायत्री रामायणम्। तपस्वाध्याय निरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं सहत्वा राक्षसान् सर्वान् यज्ञज्ञान् रघुनन्दनः ऋषिभिः पूजितः सम्यग् तेन्द्रो विजयी पुरा। विश्वामित्रः स धर्मात्मा श्रुत्वा जनकभाषितं वत्स रामुदनुः पश्य इति रागमब्रवीत्। तुष्टावास्य तदा वंशं प्रविश्य स विशाम्पतेः शयनीयं नरेन्द्रस्य तदा साध्य व्यतिष्ठित। वनवासं हि संख्याय वासांस्याभरणानि च भर्तारमनुगच्छात्यै सीतायै श्वशुरो ददौ। राजा सत्यं च धर्मश्च राजा कुलवतां कुलं राजा माता पिता चैव राजा हितकरो नृणां। निरीक्ष्य स मुहूर्तं तु ददर्श भरतो गुरुम् उटजे राममासीनं जटावल्कलधारिणं। यदि बुद्धिः कृता दुष्टमगस्त्यं तं महामुनिम् अद्यैव गमने बुद्धिं रोचयस्व महायशः। भरतस्यार्यपुत्रस्य श्वश्रूणां मम च प्रभो मृगरूपमिदं व्यक्तं विस्मयं जनयिष्यति। गच्छ शीघ्रमितो राम सुग्रीवं तं महाबलं वयस्यं तं कुरु चिप्रम् इतो गत्वाद्य राघव। देशकालौ प्रतीक्षस्व क्षममानः प्रिया प्रिये सुखदुःखसहकाले सुग्रीववशगो भव। वन्दास्ते तु तपःसिद्धाः तपसा वीतकल्मषाः प्रष्टाव्यास्तेऽपि सीतायाः प्रवृत्तिं विनयान्वितैः। स निर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् मारुतात्मजः। धन्या देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये नातं रामं राजीवलोचनम्। मङ्गलाभिमुखी तस्य सा तदासीन्म महाकपेः उपस्थस्ते विशालाक्षी प्रयता हव्यवाहनं। हितं महार्तं हृदिहेतुसंहितं व्यतीतकालायति सम्प्रीतिक्षमं निशम्य तद्वाक्यमुपस्थितज्वरः प्रसङ्गवान् उत्तरमेतद्र अब्रवीत्। धर्मात्मा रक्षसां श्रेष्ठः सम्प्राप्योपं विभीषणः लङ्केश्चर्वं ध्रुवं श्रीमानयं प्राप्नोत्यकण्टकं। यो वज्रपाता शनि सन्निपातात् न चक्षुभेनापि चचाल राजा स रामबाणाभिहतो वृषार्तः चचाल चापं च मुमोच वीरः। यस्य विक्रममासाद्य राक्षसां निधनं गताः तं मन्ये राघवं वीरं नारायणां नामयं। न ते ददृशिरे रामं दहन्तमरिवाहिनीं मोहिताः परमाश्रेण गान्धर्वेण महात्मना। प्रणम्य देवताभ्यांश्च ब्राह्मणेभ्यश्च मैथिली बद्धाञ्जलिपुटा चेदमुवाचाग्रिसमीपतः। चलना पर्वतेन्द्रस्य गणादेवाश्च कम्पिताः चचाल पार्वती चापि तदा श्लिष्टा महेश्वरं। दाराः पुत्राः पुरं राष्ट्रं भोगाच्छादनभाजनं सर्वमेवाभिभक्तं नो भविष्यति हरीश्वर। यामेव रात्रिं शत्रुघ्नः पर्णशालां समाविशत् तामेव रात्रिं सीतापि प्रसूतादारकद्वयम्। इदं रामायणं कृत्स्नं गायत्रीबीजसंयुतं त्रिसन्ध्यः यः पठे नित्यं सर्वपापैः प्रमुच्यते। यावदा वर्तते चक्रं यावती च वसुन्धरा तावत् वर्षसहस्राणि स्वामित्वम् अवधारय इति गायत्री रामायणं समाप्तम्।